सम्भाषणसन्देशसंस्कृतमासपत्रिकायां प्रकाशितानां बालकथानां ध्वनिप्रसारणम् इदं बालमोदिनी इति। कश्चन कलाकारः उत्कृष्टानां चित्राणां लेखने विशेषसामर्थ्यं तस्य। कदाचित् कश्चन धनिकः स्वस्य चित्रं लेखयितुम् इष्टवान्। चित्रकारेण तदीयं चित्रं लिखितम्। चित्रकारेण यावत् धनं याचितं तावत् दातुम् अनिच्छन् धनिकः चित्रे दोषान् प्रदर्श्य अहं यथा अस्मि तथा नास्ति एतत् इति वदन् चित्रस्य क्रयणं निराकृतवान्। चित्रकारेण अपरं चित्रं लिखितं, तदपि उत्कृष्टम् एव। तथापि धनिकः तस्मिन् अपि चित्रे दोषान् प्रदर्श्य मम सादृश्यं नास्ति एव अस्मिन् चित्रे इति अवदत्। एतस्मात् चित्रकारः नितरां खिन्नः। मित्रेण सह समालोच्य सः एकदा धनिकस्य गृहं गत्वा अवदत्, मया चित्रद्वयं लिखितं, किन्तु उभयत्र अपि भवता स्वसादृश्यं न दृष्टं तत्र। सर्वकारेण विकलाङ्गानां निमित्तं धनस्य सङ्ग्रहाय चित्रलेखनम् आदिष्टम् अस्ति। तन्निमित्तं मया लिखितं चित्रद्वयम् अपि उपयोक्ष्यामि। कथं भवेत् तत्? चित्रे अस्ति मम मुखशरीरादिकं, तस्य उपयोगः अन्यस्य कार्यस्य निमित्तं कथं सम्भवेत्? मम अपमानाय एतत् इति अवदत् धनिकः। मया लिखिते चित्रद्वये अपि स्वसादृश्यं न दृष्टम् एव भवता। चित्रस्थेषु बहुषु अङ्गेषु विकारः अपि भवता दृष्टः। यत् चित्रं भवतः न, यस्मिन् चित्रे बहवः अङ्गदोषाः स्युः, तस्य उपयोगः मया अन्यकार्याय यदि क्रियेत तर्हि का हानिः स्यात् भवतः? भवतः अपमानं कथं स्यात्? इति उक्तवान् चित्रकारः। एतत् श्रुत्वा दिग्भ्रान्तः धनिकः यथायोग्यं धनं दत्त्वा उभयमपि चित्रं क्रीतवान्।